शेषपद्धतिः त्रयोविंशी सृष्टां भूमावनन्तेन नित्यं शेषसमाधिना अहं सम्भावयामि त्वाम् आत्मानमिव पादुके। सृष्टां भूमावनन्तेन नित्यं शेषसमाधिना अहं सम्भावयामि त्वाम् आत्मानमिव पादुके। पद्माभोगात् पादुके रङ्गभर्तुः पादस्पर्शात् भोगमन्यं प्रपित्सोः शेषस्यैकां भूमिकामब्रवीत् त्वाम् आचार्याणामग्रणीर्यामुनेयः। पद्माभोगात् पादुके रङ्गभर्तुः पादस्पर्शात् भोगमन्यं प्रपित्सोः शेषस्यैकां भूमिकामब्रवीत् त्वाम् आचार्याणामग्रणीर्यामुनेयः। शेषत्वमम्ब यदि संश्रयति प्रकामं त्वद्भूमिकां समधिगम्य भुजङ्गराजः त्वामेव भक्तिविनतैर्वहतां शिरोभिः काष्ठां गतं तदिह केशवपादरक्षे। मा भूदियं मयि निषण्णपदस्य नित्यं विश्वम्भरस्य वहनाद्व्यथितेति मत्वा धत्से बलाभ्यधिकया मणिपादुके त्वं शेषात्मना वसुमतीं निजयैव मूर्त्या। तत्तादृशा निजबलेन निरूढकीर्तिः शेषस्तवैव परिणामविशेष एषः। रामेण सत्यवचसा यदनन्यबाह्यां वोढुं पुरा वसुमतीं भवती नियुक्ता। शेषत्वसीमनियतां मणिपादरक्षे त्वामागमाः कुलवधूमिव बालपुत्राः त्वद्रूपभेदशयितस्य परस्य पुंसः पादोपधानशयितामुपधानयन्ती। भरतशिरसि लग्नां पादुके दूरतस्त्वां स्वतनुमपि वन्दे लक्ष्मणस्येषभूतः। किमिदमिह विचित्रं नित्ययुक्तस्य शेवे दशरथतनयः सन् रङ्गनाथः स्वयमेव। भूयो भूयस्तिमितचलिते यस्य सङ्कल्पसिन्धौ ब्रह्मेशानप्रभृतय इमे बुद्बुदत्वं भजन्ति। तस्यानादेर्युगपरिणतौ योगनिद्रानुरूपं क्रीडातल्पं किमपि तनुते पादुके भूमिकान्या। अहीनात्मा रङ्गक्षितिरमणपादावनि सदा सतामित्थं त्राणात् प्रथितनिजसत्रत्वविभवा। अविद्यायामिन्या स्पृशसि पुनरेकाः पदवीं क्रतूनामाराध्या क्रतुरपि च सर्वस्त्वमसि नः। बहुमुखभोगसमेतैः निर्मुक्ततया विशुद्धिमापन्नैः शेषात्मिका पदावनि निषेव्यसे शेषभूतैस्त्वं। बहुमुखभोगसमेतैः निर्मुक्ततया विशुद्धिमापन्नैः शेषात्मिका पदावनि निषेव्यसे शेषभूतैस्त्वम्। इति श्रीपादुकासहस्रे शेषपद्धतिः त्रयोविंशी।